श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं षष्टितमः सर्गः जनित विश्वासः सम्पातिः पुनः श्रवणोत्कण्ठान् अङ्गदादीन् सीतावृत्तं निवेदयितुम् उपक्रमते सूर्योग्रतेजसा निर्दग्धपक्षोऽहं विन्द्ये पतितो मूर्छितः षड्रात्रोत्तरं प्राप्तचेतनः पदनप्रदेशं विन्द्यत्वेन निरधारयम् ततश्चिरपरिचितादपि तस्मात् प्रदेशादहं कथञ्चित् अवतीर्य कञ्चिदाश्रमं प्रविष्टस्तत्र वसन्तं निशाकरनामाना मुनिम् अभ्यवादये पादयोः प्रणमन्तं मां दिग्दग्धपक्षतया स मुनिः कथञ्चित् सम्पातित्वेनावधार्य पक्षतिप्लोषकारणं पप्रच्छ ततः कृतोदहं स्नातं तं गृध्रं हरियूतपाः उपविष्टा गिरौ रम्ये परिवार्य समन्ततः तमङ्गदमुपासीनं तैः सर्वैर्हरिभिर्वृतं जनितप्रत्ययो हर्षात् सम्पातिः पुनरब्रवीत् कृत्वा निःशब्दम् एकाग्राः शृण्वन्तु हरयो मम तथ्यं सङ्कीर्तयिष्यामि यथा जानामि मैथिलीम् अस्य विन्द्यस्य शिखरे पतितोऽस्मि पुराणगं सूर्यतापरीताङ्गो निर्दग्ध सूर्यरश्मिभिः लब्धसंज्ञस्तु षड्रात्रा दिवसो विह्वलन्निव दीक्षमानो दिशः सर्वा नाभिजानामि किञ्चन ततस्तु सागरान् शैलान् नदी सर्वासरांसि च वनानि च प्रदेशांश्च निरीक्ष्य मतिरागता हृष्टपक्षिगणाकीर्णः कन्दरोदरकूटवान् दक्षिणस्योदगे स्थिरे विन्द्योयमिति निश्चितः आसीत् छात्राश्रमं पुण्यं सुरैरपि सुपूजितं ऋषिर्निशाकरो नाम यस्मिन् अग्रतपा भवेत् अष्टौ वर्षसहस्राणि तेनास्मिन् नृषिणा गिरौ वसतो मम धर्मज्ञे स्वर्गते तु निशाकरे अवतीर्य च विन्द्याग्रात् कृच्छ्रेण विषमाच्छनैः तीक्ष्णदर्भा वसुमतीं दुःखेन पुनरागतः तं ऋषिं द्रष्टकामोऽस्मि दुःखेनाभ्यागतो दृभृशं जटायुषा मया चैव बहुशोधिगतो हि मम सः तस्याश्रम पदाभ्याशो बहुवार्ता सुगन्धिनः वृक्षो नापुष्पितः कश्चित् अधपलो वा न दृश्यते उपेत्य चाश्रमं पुण्यं वृक्षमूलमुपाश्रितः द्रष्टुकाम प्रतीक्षे च भगवन्तं निशाकरम् अतः पश्यामि दूरस्थं ऋषिं ज्वलित तेजसं कृताभिषेकं दुर्दर्शम् उपावृत्तम् उदङ्गमुखं तं वृक्षा स्मृमरा व्याघ्राः सिंहानासरीसृपाः परिवार्योपगच्छन्ति दान्तारं प्राणिनो यथा ततः प्राप्तं ऋषिं ज्ञात्वा तानि सत्त्वानि वै यतुः प्रविष्ठे राजनि यत्ता सर्वं नाम सामात्यकं बलं ऋषिस्तु दृष्ट्वा मां तुष्टः प्रविष्टश्चाश्रमं पुनः मुहूर्तमात्रान् निगम्य ततः कार्यमपृच्छत
सौम्य वैकल्यतां दृष्ट्वा रोम्णां ते नावगम्यते अग्निदग्ध विमौ पक्षौ प्राणाशापि शरीरके गृध्रौ द्वौ दृष्टपूर्वौ पूर्वौ मे मातरिष्वसौ जने गृध्राणां चैव राजानौ भ्रातरौ कामरूपिणौ ज्येष्ठो वितस्त्वं सम्पाते जटायुरन अनुजस् अनुयस् अनुयस्तत तव मानुषं रूपमास्ताय गृणि गन्नीतां चरणौ मम किं ते व्याधिसमुत्थानं पक्षयोः पतनं कथं दण्डो वायं धृतः केन सर्वमाख्याहि पृच्छतः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे षष्टितमः सर्गः।